ओङ्कारा नवमज्जगे त्रिपधगे ओङ्कार बीजात्मिके ओङ्कारेण सुखप्रदे सुभकरे ओङ्कारबिन्दुप्रिये ओङ्कारे जगदम्बिके शशिकले ओङ्कारपीठस्थिते दासोऽहं तव पादपद्मयुगणं वन्देऽखिलाण्डेश्वरे ह्रीङ्काराणववर्णमध्यनिलये ह्रीङ्कारवर्णात्मिके ह्रीङ्काराब्धिसुचारुचान्द्रकधरे ह्रीङ्कारनादप्रिये हरिङ्कारे त्रिपुरेश्वरी सुचरिते ह्रीङ्कारपीठस्थिते दासोऽहं तव पादपद्मयुगलं वन्दे अखिलाण्डेश्वरी श्रीचक्राङ्कितभूषणोज्ज्वलमुखे श्रीराजराजेश्वरे श्रीकण्ठाधशरीरभागनिलये श्रीजम्बुनाथप्रिये श्रीकान्तस्य सहोदरे सुमनसे श्रीबिन्दुपीठप्रिये दासोऽहं तव पादपद्मयुगलम् वन्दे अखिलाण्डेश्वरे कस्तूरी तिलकोज्ज्वले कलिहरे क्लीङ्कारबिजात्मिके कल्याणे जगदीश्वरे भगवते कादम्बवासप्रिये कामाक्षी सकलेश्वरी शुभकरे ಕ್ಲಿಂಗಪೀಠಸ್ತಿ ದಾಸೋಹಂ ತವ ಪಾಪದ್ಮುಗಳ ವಂದೇ ಅಖಿಲಾಂಡೇಶ್ವರಿ ನೇ ನಾರದುಂಬುರಾನು ನಾರಾಯಣೀ ಮಂಗಳೇ ನಾನಲಂಕೃತನೂಪುರಧರೆ ನಸಾಮಣಿ ಭಾಸುರೆ ನಾನಾ ಭಕ್ತ ಸುಪೂಜ್ಯ ಪಾದ ಕಮಲೆ ನಾಗಾರಿ ನಾಗರಿಮಸ್ಥಳ ದಾಸೋಹಂ ತವ ಪಾಪದ್ಮುಗಳಂ ವಂದೇ ಅಖಿಲಾಂಡೇಶ್ವರ ಶ್ಯಾಂಗೀಶರದಿಂದು ಕೋಟಿ ವದನೆ ಸಿದ್ಧಾಂತಮಾರ್ಗಪ್ರಿಯೇ ಶಾಂತ ಶಾರದ ವಿಗ್ರಹೇ ಶುಭಕರೆ शस्त्रादिषड् दर्शने सर्वाणि परमात्मिके परशिवे प्रत्यक्षसिद्धिव्रदे दासोऽहं तव पादपद्मयुगलं वन्दे अखिलाण्डेश्वरे माङ्गल्ये मधुरप्रिये मधुमती माङ्गल्यसूत्रोज्वले माहात्म्यश्रवणे सुते सुतमयि माहेश्वरे चिन्मये मान्धातृप्रमुखादिपूजितपदे प्रदे दासोऽहं तव पादपद्मयुगलं वन्ते अखिलाण्डेश्वरे तत्त्वे तत्त्वमयि परात्परमयि ज्योतिर्मयि चिन्मयि नादे नादमयी शिवमये तत्त्वार्धसारात्मिके शब्दब्रह्ममयी चराचरमयी वेदान्तरूपात्मिके दासोऽहं तव पादपद्मयुगलम् वन्देयखिलाण्डेश्वरी कदम्बवृक्षमूले त्वं वासिनि सुभधारिणि धराधरसुते देवी मङ्गलं कुरु शङ्करे ध्यात्वा त्वां देवी दशकं ये पठन्ति भृगोर्दिने तेषां च धनमायुष्यमारोग्यं पुत्रसम्पदः इति श्री अखिलाण्डेश्वरी स्तोत्रं सम्पूर्णम्